Please like and subscribe Tanisha's Classics and press the bell icon. Om Namah Shivaya. देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहेमकिङ्किनीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवं भजे। कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं नराध्रुवम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः क्रतौ श्रीकालभैरवाष्टकं सम्पूर्णम्। ॐ नमो श्रीकालभैरवाय। अथ श्रीकालभैरवस्तोत्रम्। श्रीगणेशाय नमः। देवाऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भालनेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमोचिन्त्य प्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कङ्कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्धाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्यमौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं श्मशाननिलयाय ते वेतालभूतकुष्माण्डग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालने नमो ब्रह्मादिभर्वन्द्यपदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः।